श्रीः श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीलक्ष्मी हयवदन रत्नमाला स्तोत्रम्। वागीशाख्या श्रुतिस्मृत्युतशुभ तनोर्वासुदेवस्य मूर्तिः ज्ञाता तद्वागुपज्ञं भुवि मनुजवरैर्वाजिवक्त्रप्रसादात्। प्राख्याताश्चर्यशक्तिः कविकथकहरिः सर्वतन्त्रस्वतन्त्रः। त्रय्यन्ताचार्यनामा मम ह्यदि सततं देशिकेन्द्रः स इन्दाम्। सत्त्वस्तं नाभिपद्मे विधिमतदिदिचं राजसं तामसं चाद्। बिन्दोरुत्पाद्य ताभ्यामपह्यतमखिलं वेदमादाय दात्रे। दत्त्वा द्राक्तौ च हत्वा वरगणमदिशद्वेदसे सत्र आदौ। तन्त्रं चौपादिशद्यस्स मम हयशिरा मानसे सन्निधत्ताम्। अद्यास्तेङ्कं परावक् वरहयशिरसो भर्तुराचार्यकेया। वाञ्छावानैतरेयोपनिषदि चरमात् प्राक्तने खण्ड आदौ। यस्या वीणां च दैवीं मनसि विनिदधत्ख्यातिमेत्यन्त्यमन्त्रे। शेषाना सर्ववाचो मम हृदयगता चारु मां वादयेद्वाक्। कृष्णं विप्रायमेकं विदुरपि बहुधा वेदयोरादिमान्ते। स्रष्टा विस्रं समानस्वमत समददाच्छन्दसां येन दानात्। कृष्णं विष्णुं च जिष्णुं कलयितुरपि यत्संहितामायुरक्तं। वाक्लिष्टं प्राणमेनं हयमुखमनुसन्दधत्महे किं मृतान्यैः। प्रख्यातायाश्वलायन्यधिकफलदशश्लोक्यभिख्यातदन्तः। श्रुत्युक्ता वाक् सरस्वत्यपि हयमुखते शक्तिरन्यानयुक्ता। पूर्णा त्वच्छक्तिरद्रं भवति विधिवधूर्या नदी स कलास्यः। युक्त्युक्तेर्ब्रह्मवैवर्तयः समुदिता स्यात्परा निभ्रगान्या। श्रीहर्षो विष्णुपत्रीं वदति कविरिमां नैषधे मल्लिनाथः। ख्यातामेतां पुराणे हयमुखभुवि च स्थापितां विष्णुपार्श्वे। दीवमित्वार्थजप्यं दिनमुखसमये शौनकस्फूक्तमस्याः। श्रीयुक्तं ब्रह्मचरस्मृतिकृदपि तदा चिन्तनीयं तथैनाम्। वागाम्बृण्यादिसूक्ते निरवधि महिमा या श्रुता वाक्च देवी। पूर्वे सूक्तेऽपि हंसस्त्वमधिकमहिमा विश्रुतो ब्रह्मचर्यः। युक्तावारण्यकेतौ कथितबहुगुणौ सामनी संहितेत्य। प्याराब्द्यो यूहरूपी हयमुखविदिति ज्ञानिनां कर्मभिस्त्वम्। इन्दो वृत्रं हनिष्यन् सखिवरवितरं विक्रमस्वेति विष्णुम्। सम्प्रात्यातो हतारिस्तत उपजनित ब्रह्महत्या पुनन्यैः। सूक्ताभ्यामाहुतिं यं प्रति परमजुहोन्मूर्धि गन्धर्व एको। देवानां नामधारी स मम दृढमतावद्य वाचस्पतिस्सात्। वेदे चान्तर्वणाख्ये प्रथमत उदितं यत्त्रिशप्तीयसूक्तं। तन्मेधा जन्मकर्माङ्गमिति निगदितं कौशिकेन स्वसूत्रे। मेधा कामः पुमान् यस्तु रगमुख ततः सर्वलोकाधिनाथं। ध्यायेत् वाचस्पतिं त्वां प्रभवति सकलसुच्युतार्थो प्रकम्प्यः। नासन्नो सप्तदानीमपि तु कमलयवा वातमेकं तदानीत्। तस्माद्यन्तपरं किञ्चिदपि न तमसा गूढमग्रे प्रकेतम्। अद्वाको वेदहेतुं द्विविधमविगुणं वासुदेवाभिधानं। व्यूहं त्वां प्रातरक्षं हयमुख भगमाहु क्रमात्तैत्तिरीयाः। प्रातः पूज्यं भागाख्यं प्रथममकथयन् वह्नुचाह पञ्चमेतो। नासत्सूक्तेष्टमे प्राग्वदपि समवदन् तैत्तिरीयक्रमात्त्वाम्। पाराशर्योऽवतीर्णं वदति हयमुखातवर्णः कौशिकस्त्वां। मेघार्थं प्रातरक्ष्यं भगमनुमनुते संहिताप्याह साधु। प्रद्युन्मान्तं त्रिपाद् भास्वर अवपुरमृतं वासुदेवादिबृन्दे। पादस्तत्रानिरुद्धो भुवि तत उद भूतात्म भुवि
दिज्ञाः हुत्वा त्वां यज्ञरूपं हयवदनजितन्ते स्तुतिं तन्वतेतः निर्णीतं सर्ववेदेष्वनुपममिति तत्पौरुषं सूक्तमाप्तैः सर्वे वेदाः प्रजाश्च प्रचुरबहुविधाः संश्रयन्ते यमेकं शास्ता योऽन्तः प्रविष्टस्वयमपि दशदात्माचरत्यर्णवेयं ब्रह्मा चैकोन्वविद्वरिमिह दशहोतारमन्तश्च चन्द्रे देवा सन्तं सयनं न हि विदुरवतात्सोद्य वाचस्पतिर्मां यस्मात् ब्रह्मा च रुद्रसकलजगदितं जायते अन्तर्बर्हि यत् व्याप्ता सत्तां च यस्मिन् लयमपि लभते यश्च तुर्वेदमूर्तिः विष्णुर्नारायणोऽष्टाक्षर पदविदितो देवकी पुत्र एको योऽतर्वाङ्गे मधोसूदन उपनिषद ज्ञायते मे स इन्दां शक्ति स्वाभाविकी सात्र च विविधपरा श्रूयते ज्ञानमेवं त्रेधा तत्र क्रियेत्तं बलमपि तदसो वासुदेवः सहंसः यो ब्राह्मणं विदाय प्रथममत परान् प्राहिणोत् सर्ववेदान् तस्मै देवं प्रपद्ये शरणमहमिमं चामृतस्यैष सेतुः वर्म्यो विष्णुर्धनुर्ज्यां हयवदनवराग्नेच्छया चिच्छिदुस्तत् कोट्याच्छिन्नं च विष्णोः शिर इति गदितं यत्प्रभाग्यार्थवादे तच्छीर्षं याजमानं श्रुतिमुखतम् इदं स्थापितं युक्तितोऽपि प्रादुर्भावः स गौणो बहुमुखहरिवंशादिनिर्धारितो वा शुक्लं वेदं विवस्वानुपदिशसि परं याज्ञवल्क्याय वाची वेदैकार्तैर्वचोभिर्मिता मिदमखिलां नायदिकीकारिणीम्यां वाग्देवीं मोक्षधर्मे कथयति मुनिराट् तत्कृपालब्धभूमा त्वच्चक्तिस्तेत्यकम्पं हयमुखगदितं ब्रह्म वैवर्तवाग्भिः तस्माद्वेदेऽपि तत्रोपनिषद बृहदारण्यके काण्ड आत्मा त्वां वाग्देव्यां सहादौ जनयसि मिथुनीभूय सर्वांश्च वेदान् दातारं तस्य पुत्रीं तदनु तदुभयद्वारिकां व्यष्टिसृष्टिं तद्यज्ञाराधितोऽस्मै हयवदन वराण्यच्चसीति प्रतीमः तुर्येऽध्याये द्वितीयं तुरगमुख शिशुब्राह्मणं व्यूहरूपं प्राणं स्तूनां शिशुत्वां चमसमपि शिरोर्वाग्बिलं चोर्ध्वभुद्रं सप्तानां देवतानामधिककरणममितेन्द्रियाणां जयार्थं वाचष्टम्या यतु त्वां परिकलयति तद्ब्रह्म भक्तातिहारी दद्यङ्कातर्वनोश्रिति त्रिदश कृतशिरोधारण दश्वमूर्धा ताभ्यां प्रावक्यत्तत्त्वं हयमुख समुपादिच्छ देतद्यदार्थम् एतावत्येव तत्त्वे कलिभयवशत स्थाम साशतदीनं तावत् कं शीर्षमाहुर्भुवि जनिसमये त्वत्कटाक्षातिदूराः दद्यान्तवर्णो यो हयमुख बृहदारण्यके काण्ड आदौ आह प्रावज्ञतत्त्वं यदपि शतपथे दीक्षणीयार्थवादे विष्णावक्यं तत्त्वमुक्तं पुनरुपनिषदि ब्रह्म वाग्वीशरूपं यच्च प्रोक्तं तृतीये तदपि च स मधुब्राह्मणे भक्तितुर्ये वाचा देव्या निरुद्वेन च सृजति जगत्सर्वमित्यग्रभुक्तो वाहास्यो वासुदेवः स पर इति मधुब्राह्मणं स्थापयित्वा दद्याङ्कातवर्णोश्रिति दशहितमधुत्वाष्टकक्षोपदेष्टा तत्त्वं जानाति चेत्यप्यखिल शुभतनुं वक्ति वागीश्वरं त्वां दद्याङ्कातवर्णो सावुपदिशति मधुब्राह्मणं त्वाष्टकक्ष्यं यत्तत् नारायणाख्यं कविचमिति समागुष्यते सात्विकाग्रैः वृत्रस्येदं वदालायालमिति हयमुख ब्रह्म विद्येति तत्त्वं वागीशैतेन जानन्यनग तव कृपा ब्राह्मदां ये प्रयाताः तत्त्वं नारायणाख्योपनिषदि कथितं पञ्चरात्रोत्तररीत्या तन्नामाख्यान आहाश्वमुख विशदमाद्यं च धर्मं मुनीन्द्रः गीतायां सङ्गृहीतं विशदयितुमनाः कृष्णवाहाननैक्यं
ब्रूते वेदोति तत्त्वं स्थिरयति च तदत्रोक्त एकान्ति धर्मे आदौ नारायणं तं वदति मधुजितं देवकी पुत्रमन्ते वेदान्तौ मोक्षधर्मे बरहय शिरसं प्राह कृष्णस्वमेव इत्यालोच्यैव योगी कलिजिदबिजगौ तत्क्रमात् स्थैति मध्ये वाहस्य त्वां शठारिर्मुनिरपि मनुतेष्वं पुरः कृष्णमन्ते जन्मादीनां निदानां कतिचिद कथयन् देवमेकं तथान्ये देवीमेकां विदुस्तन्मिथुनमविकलं ब्रह्म वेदान्तवेद्यम् इत्येवं स्थापयित्वा चिदचिदवियुतं श्रीमदेकं तदित्य प्याचाख्यौ मोक्षधर्मे हयमुखजनिवृत्तापदेशान्मुनीन्द्रः श्रावण्यां तेवतारे हयमुखनिगमोद्वारणात् तत्त्वबुद्धेः ऋग्वेदोपक्रमस्तच्च वनभ इति निश्चिन्वते ब्रह्मचाग्रयः प्रारम्भः पौर्णमस्यां यजुष इति परे याजुषाः सङ्गिरन्ते तत्त्वेदोपक्रमान्ते भुवि विधिवशगास्वां समाराधयन्ति विष्णोः पत्री परा वागीति बहुमनते भारती यां यदीशः प्रत्युः प्राक् पञ्चरत्रं श्रुतिमपि समुपादि छदित्याधारेण तद्वागाश्लिष्टमूर्तिं हयशिरस उपाराधयन्ती निशम्य श्रीभाष्यं लक्ष्मणाय स्वपतिविदितयत्याकृतिं बिभ्रतेदात् वागीशानस्य मन्त्रं श्रुतिशिखरगुरुस्थाक्ष्यलक्ष्यं जपित्वा तत्कालप्राप्तललामृतमपि बदहीन्द्राख्यपुर्यां यतीन्द्रोः मातुर्भ्रातुस्तानुजोत्तमगुणकुरुकाधीशवंशचितां तन् मूर्तिं सम्प्राप्य काञ्च्यां स्वयमपि चिरमाराध्य भक्तिभूम्रा काले वेदान्तसूरिः स्वपदमुपगतं ब्रह्मतन्त्रस्वतन्त्रं शिष्याग्र्यं मूर्तिमेनां समनयदत तच्चात्र पारम्परितः सेयं वागीशमूर्तिर्गुरुवरपरकालादिभिः सेव्यमाना रम्यास्थान्यां त्रिकालं विलसति विहिताचार्य कर्णाटदेशे धर्मं पूर्वाश्रमोक्तं सुकरमपि न कृत्वान्तिमोक्तस्य तस्या नुष्ठाने शक्तिभीतं हयमुखकृपणं लम्बयित्वाश्रमं तं शोभोद्रे कादिनार्चा विषय उपगते कोटिपूज्यां तुलस्या स्वोपाख्या व्याकृति चाकलयसि कियति मय्यनर्गा दयाते इत्थं वागीशपादो युगल सतत संसेवनार्चादिदीक्षः तत्रैतां नव्यरङ्गैश्वर यतिरनगामापयद्रत्नमालं येनान्नित्यं पठन्तो भुवि मनुजवरा भक्ति भूम्नेप्सितान् सर्वान् विन्दन्ति वाहाननवरकरुणा पाङ्गदाराभिषेकात् श्रीलक्ष्मी हयवदन रत्नमाला स्तोत्रं समाप्तम्।